नमो नमः। प्रतिदिनं संस्कृतं पार्ट 52। मै कम इन टीचर? अहम अंतः आगच्छामि आचार्य। यस कम इन। आम आगच्छतु। मै आई गो टू वाशरूम? अहम शौचालयं गच्छामि। मै आई ड्रिंक वाटर? अहम जलं पिबामि। डिड यू अंडरस्टैंड? अवगतं किम? I didn't understand. Can you please explain again? ना अवगतं। कृपया पुनः एकवारं स्पष्टतया प्रतिपादयतु। Now I understood. इदानीम् अवगतम्। If you have any doubts, ask me. सन्देहाः सन्ति चेत् पृच्छन्तु। Thank you. धन्यवादः. Let us meet again. पुनर्मिलामः।